वक्षस्थल नित्यवास रसिकां तत्क्षान्ति संवर्धिनी पद्मालंकृत पाणि पल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादि गुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा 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 पाहि मां पाहि अलमेल्मङ्गा। सुप्रसन्ना पाहि अलमेल्मङ्गा समुद्रतनया पाहि अलमेल्मङ्गा सुरपूजिता पाहि अलमेल्मङ्गा सरोजहस्ता देवी अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा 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 पाहि मां पाहि अलमेल्मङ्गा। नमः सदसस्पतये नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रथसभां मे गोपाय ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमाजुरुपासतां देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेशमूर्जन्दुहानाधेर्निर्वागस्मानुपजुष्टुतैतो अयं मुहूर्तः सुमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु। अशेषे हे परिषत् भवत्पादमूले मया समर्पिताम् इमां सौवर्णीं दक्षिणां यत्किञ्चित् दक्षिणां यथोक्तदक्षिणामिव ताम्बूलं च स्वीकृत्य अत्रोपविष्टानाम् एतेषां भगवद्भागवत आचार्याणां सन्निधौ विज्ञापनं मया क्रियते। क्रियमाणं विज्ञापनम् अवधानेन श्रूयताम्। अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य अगणितानेकदिव्यावतारस्य परव्यूहविभव अन्तर्यामि अर्चारूपेण अवस्थितस्य श्री श्रीनिवासस्वामिनः अस्याः देवदेव्याः भगवत्याः श्री पद्मावती महालक्ष्म्याः सन्निधौ अनुष्ठीयमान लक्ष्मी पूजा कर्मणि श्री पाञ्चरात्र भगवच्छास्त्रोक्त प्रकारेण संभावित नियमेन संभावित द्रव्येण यथाज्ञानतः करिष्यमान कर्म कर्तुं योग्यता सिद्धिरस्त्विति भवन्तः महान्तः अनुगृह्णन्तु योग्यता फलसिद्धिरस्तु। ओम मम आग्ने वर्चो विहवे स्वस्तु भजन्त्वेन्धानास्तनुवं पुषेम मह्यं नमन्तां प्रतिशश्चतस्रस्त्वयाध्यक्षेण पृतनाजयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मह्यं वातः पवतां कामे अस्मिन् मयि देवा द्रविणमायजन्तां मय्यासीरस्तु मयि देवहूतिः
देव्याहोतारावनिषन्तपूर्वेरिष्टा श्यामतनुवासु वीराः मह्यं यजन्तु ममजानि हव्याकूतिः सत्या मनसो मे अस्तु येनो मानिगाङ्कदमच्चनाहं विश्वे देवासो अधिवोचता मे दैवीशुडर्वीरुणः कृणोत विश्वे देवास इह वीरजद्वम् माहास्महि प्रजया मातनोभिर्मारधामद्विषते सोमराजन् अग्निर्मन्युन् प्रतिनुदन् पुरस्ताददब्धो गोपा परिपाहि नस्त्वम् प्रत्यञ्चोयन्तु निकुतः पुनस्ते मयिषां चित्तं प्रबुधा विनेशत् धाता धातॄणां भुवनस्य जस्पतिर्देवगं सवितारमभिमातिशाहम् इमै यज्ञमश्विनो भाः बृहस्पतिर्देवाः पान्तु यजमानन्यर्धात् उर्व्यजानो महिषः सर्म यगुं सदस्मिन् हवे पुरुहूत पुरुक्षु स नः प्रजायै हर्यश्वमृढयेन्द्रमानो रीरिषो मापरादाः येन सपत्ना अपते भवन्विन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरि स्पृशं मोग्रञ्छेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगोजिद्धनजिदश्वजिद्यः इमन्नो यज्ञं विहवेदुषस्वास्य कर्मो हरिवो मेदिनन्त्वा ब्रह्मादीनां गुरुं पूर्वम् इन्दिरागृहमेदिनम् पाञ्चरात्रप्रवक्तारं वन्दे नारायणं प्रभुं पराशरं च मैत्रेयं भारद्वाजं कपिञ्जलं वसिष्ठादिमुनीन् वन्दे पाञ्चरात्रप्रवर्तकान् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्विरदवक्त्राद्याः पारिषद्याः परशतं विघ्नन्ति सततं विश्वक्षेणन्तमाश्रये लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेन्द्रयुगं स्मरामि आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भोजो भोजो नमाम्यहम् श्रीलक्ष्मीनारायणाभ्यां नमः श्रीसीतारामाभ्यां नमः श्रीभूनीला अलर्मेल्मङ्गा समेत श्रीनिवासपरब्रह्मणे नमः केशवादिचतुर्विंशतिमूर्तिभ्यो नमः चण्डादिद्वारपालकेभ्यो नमः पराङ्कुशपरकालयामुनयतिवरादि पूर्वाचार्येभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो वेदविद्भ्यो नमः दर्भेष्वासीनः दर्भान्धारयमानः पवित्रपाणिः प्राणानायम्य श्री गोविंद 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 श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शताब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे कृष्णाकावेर्योर्मध्यदेशे भगवदालये भगवत्सन्निधौ श्री पद्मावती नायिका समेत श्रीनिवासस्वामिनः दिव्यसन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्टिसंवत्सराणां मध्ये इदानीं श्रीपराभवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे कृष्णपक्षे द्वितीयायां शुभतिथौ वासरः वासरस्तो भृगुवासरयुक्तायां शुभनक्षत्र धनिष्ठा नक्षत्रयुक्तायां शुभयोग शुभकरण श्रीविष्णुयोग श्रीविष्णुकरण एवं गुण सकलविशेषण विशिष्टायाम् अस्यां द्वितीयायां शुभतिथौ देवदेवस्य भगवतो वासुदेवस्य
श्रियः पतेः पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य जगत्कुटुम्बिनः जगत्संरक्षणार्थं लीलया अर्चारूपेण अवतीर्णस्य श्री श्रीनिवासस्वामिनः दिव्य सन्निधौ अस्याः देवदेव्याः पद्मावती महालक्ष्म्याः दिव्यसन्निधौ अनुष्ठीयमान लक्ष्मीपूजाकर्मणि आरम्भात् अवसानपर्यन्तं सकलकार्यनिर्विघ्नेन परिसमाप्त्यर्थम् आदौ विश्वक्सेनाराधनं करिष्ये तदङ्गपात्रासाधनं करिष्ये इति संकल्प्य ॐ तुं हुं घण्टायै नमः इति घण्टाम् ॐ ध्यों ध्योमोद्गिरायै नमः ॐ रं जगज्ज्योतिरूपायै नमः इत्यभ्यर्च्य पात्रे ॐ यं शोषयामि ॐ रं दाहयामि ॐ वं प्लावयामि ॐ श्रीं सुरभ्यै नमः सुरभिमुद्रां दर्शयामि अस्मिन् पात्रे श्रीं श्रियै नमः गङ्गायै नमः सरस्वत्यै नमः वरुणाय नमः शान्त्यै नमः वैकुण्ठात् विरजानद्यै नमः आगच्छागच्छेति विरजानदीं ध्यात्वा आगतां तामभ्यर्च्य नमो नारायणाय सप्तताभिमन्त्र्य ॐ रं सहस्रारहुं फट् सर्वत्र प्रोक्षयेत् अस्मिन् विदर्भकूर्चे ॐ भोः विश्वक्सेनमावाहयामि ॐ भुवः विश्वक्सेनमावाहयामि ॐ सुवः विश्वक्सेनमावाहयामि ॐ भूर्भुवः सुवः विश्वक्सेनमावाहयामि प्रणामादिमुद्रां दर्शयामि विश्वक्सेनमुद्रां प्रदर्श्य विश्वक्सेनाय नमः प्रार्थयेत् श्रीमान् सूत्रवतीनाथो गजाश्वमुखसेवितः प्रसन्नवदनः शान्तः प्रभाकरसमप्रभः वेत्रपाणिर्हृषीकेशो विश्वरक्षापरायणः भक्तान्तराय विध्वंसी आर्यामाद्यः कृपानिधिः विश्वक्सेनं चतुर्बाहुं शङ्खचक्रगदाधरम् आसीनं तर्जनीहस्तं विश्वक्सेनं तमाश्रये विश्वक्सेनाय नमः आसनं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकेन स्नपयामि ॐ आपोहिष्टामजो भुवस्तान ऊर्जेदधातन महेरणाय चक्षुषे शिवतमोरजस्तस्य भाजयते हनः उषदीरिव मातरः तस्मादरङ्गमामभोजस्य क्षयाय जन्मत आपो जनयथा स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि विश्वक्सेनाय नमः वस्त्रार्थम् उपवीतार्थम् ऊर्ध्वपुण्ड्रार्थम् अक्षतान् समर्पयामि परिमलगन्धं समर्पयामि गन्धस्योपरि अलङ्करणार्थं हरिद्राचूर्ण कुङ्कुमादिचूर्णान् समर्पयामि पुष्पान् समर्पयामि पुष्पैः सम्पूजयामि ॐ सपरिवाराय श्रीमते विश्वक्सेनाय नमः ॐ श्रीमते नमः ॐ सेनेशाय नमः ॐ सर्वबालकाय नमः ॐ शोभनाङ्गाय नमः ॐ मणिकुण्डलधराय नमः ॐ तप्तकाञ्चनभूषणाय नमः ॐ करिवक्त्राय नमः ॐ हरिप्रियाय नमः ॐ सर्वशास्त्रार्थतत्त्वज्ञाय नमः ॐ सर्वाभीष्टफलप्रदाय नमः ॐ श्रीमते सूत्रवतीनायिका समेत विश्वक्सेनाय नमः धूपमाघ्रापयामि वाद्यम् ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृताय जातमग्निं कविगुं सम्राजमथिजनयन्त देवाः दीपं सन्दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि सम्भवितफलानि निवेदयामि प्रोक्ष्य परिषिज्य शोषणदाहनप्लावनानि कृत्वा सुरभिमुद्रयामृतीकृत्य ॐ हं हं हम् इदमिदं गृहाण स्वाहा इति ग्रासमुद्रया निवेद्य मध्ये मध्ये पानीयं समर्पयामि हस्तौ विशोधयामि पादौ प्रक्षालयामि गण्डूषणं समर्पयामि ताम्बूलं समर्पयामि मुखवासार्थं ताम्बूलचरणानन्तरं शुद्ध आचमनीयं समर्पयामि आनन्दमङ्गलकर्पूरनीराजनं सन्दर्शयामि
ॐ मानो हि गुंसेज्जातवेदो गामस्वं पुरुषं जगत् अभिप्रदग्न आदहि श्रिया मा परिपादया विश्वक्सेनाय नमः अनया ध्यानावाहनादि षोडशोपचारपूजया विश्वक्सेनः सुप्रीतः सुप्रसन्नः वरदा भवतो उत्तरे शुभकर्मण्यविघ्नमस्त्विति अनुगृह्णन्तु भवन्तः उत्तरे शुभकर्मणि अविघ्नमस्तु आचार्यः पुनः प्राणानायम्य संकल्प्य पूर्वोच्छरित संकल्पित विधानेन अनुष्ठीयमान लक्ष्मी पूजा कर्मणि कुंकुमार्चन कर्मणि सकल द्रव्य शुद्ध्यर्थम आत्मशुद्ध्यर्थम पूजोपकरण शुद्ध्यर्थम वृद्ध्यर्थम अभ्युदयार्थं च एभिः महाजनैः श्रीवैष्णवैः सह वासुदेव पुण्याहवाचनं करिष्ये इति संकल्प्य विश्वक्सेन यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनः आगमनाय च विश्वक्सेन यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च विश्वक्सेन प्रसादं स्वयं शिरसि धारयेत् यजमानस्य शिरसा गृह्णातु चरणं पवित्रमिति भूमिं सम्प्रोक्ष्य चरणं पवित्रं विततं पुराणै येन पूतस्तरगजश्रुतानि तेन पवित्रेण शुद्धेन भूताति पाप्मानमरादिन्दरेम विष्णोरराटमसीति दर्भैः सम्मार्जयेत् ॐ विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोश्चप्रे स्था विष्णो सूरजि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवेत्ता गन्धद्वारामिति गोमयेनानुलिप्य ॐ गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करेषिणीम् ईश्वरीं सर्वभूतानां त्वामिहो बह्वये श्रियं धनुर्धरायेति भूमिं सम्प्रार्थ्य ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धराः प्रचोदयात् देवस्य त्वेति भूमौ अक्षतान् विकीर्य ॐ देवस्य त्वाच विजः प्रथवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां मादधे आप उन्दन्त्विति पञ्चचूर्णैरलङ्कृत्य ॐ आप उन्दन्तु जीवसे दीर्घायुत्वाय वर्चसे यस्ता हृदा कीरिणा मन्यमानो मर्त्यं मर्त्यो जोहवीमि युवासुवासा इति वस्त्रं निधाय ॐ युवासुवासाः परिवीत आगात् सबुश्रेयान् भवति जायमानः तन्धीराजः कवय उन्नयन्ति स्वाधिजो मनसा देवयन्तः ग्रीष्मो हेमन्त इति धान्यपीठं प्रकल्प्य ॐ ग्रीष्मो हेमन्त उदनो वसन्तः शरद्वर्षा सुवितन्नो अस्तु तेषां ऋतूनागुं शतधारधानान्निवादयेषामभये स्याम शन्नो देवीर्ति शतपत्रपद्मं विलिख्य ॐ शन्नो देवीरभिष्टजापो भवन्तु पीतये संयोरभिश्रावन्तुनः धन्वनागेति प्राबुदगग्रं दर्भानास्तीर्य धन्वनाता धन्वनाजिञ्जयेम धन्वनातीव्रा समुदोजयेम धनशत्रोरपकाहं गृणोति धन्वना सर्वाः प्रदिशो जयेम शन्नो देवीरभिष्टया आपो भवन्तु पीतये श्रीयोरभिश्रावन्तुनः देवस्य त्वेति कूर्चं निक्षिप्य ॐ देवस्य त्वादविदुः पृथवे अश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां मादधे प्रभो यज्ञेष्विति चूतपल्लवान् निक्षिप्य ॐ प्रभो यज्ञेषु देवयन्तो अर्चन्द्या वा नमोऽभिपृथिवी निषद्यै येषां ब्रह्माण्यसामानि विप्रा विश्वग्वयन्ति वनिनो न शाखाः याः फलनीर्ति नारिकेलफलं निक्षिप्य ॐ याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिः प्रसूतास्तानो मुञ्चत्वं हसः अस्मिन् कुम्भे तस्मिन् ॐ परमधामावस्थित मदनुग्रहकाम्यज उद्यतावतार इहाभिमतमन्त्रसिद्धिज मन्त्रशरीरों नमो नमः ॐ व्रं सहस्रारहुं फट् भगवन् सुदर्शनाय नमः आगच्छागच्छेत्यावाक्य प्रणामादिमुद्रां दर्शयामि चक्रमुद्रां दर्शयामि सुदर्शनाय नमः प्रार्थयेत्
शङ्खं चक्रं च चापं परशुमशिमुषं शूलपाशाङ्कुशास्त्रम् बिभ्राणं वज्रखेटे हलमुसलगदा कुन्तमत्युग्रदंष्ट्रम् ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषम् ध्यायेत् षट्कोणसं सकलरिपुजनप्राणसंहारचक्रम् सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात् सुदर्शनाय नमः हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि मुखे शुद्ध आचमनीयं समर्पयामि औपचारिकेन स्नपयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थम् उपवीतार्थम् अक्षतान् समर्पयामि परिमलगन्धं समर्पयामि पुष्पान् समर्पयामि पुष्पैः सम्पूजयामि ॐ आचक्राय नमः ॐ विचक्राय नमः ॐ सुचक्राय नमः ॐ सूर्यचक्राय नमः ॐ ज्वालाचक्राय नमः ॐ श्री महासुदर्शनचक्राय नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि धूपमाघ्रापयामि वाद्यम् पद्मनाभकराम्भोजपरिष्काराय मङ्गलम् भवद्भिः अनुज्ञातः पुण्याहं वाचयिष्ये वाच्यताम् ॐ स्वामिनः मनस्समाधीयतां समाहितमनसः स्मः प्रसीदन्तु भवन्तः प्रसन्नाः स्मः भवद्भिरनुज्ञातः पुण्याहं वाचयिष्ये वाच्यताम् ॐ भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतः कर्म करिष्यामि भगवानेन स्वनीजाम्यस्वरूपस्थितिप्रवृत्तिस्वसेजतैकरसेन अनेनात्मना स्वार्थस्वकर्तृभावेन स्वकीयकल्याणतम लक्ष्मीपूजाकर्मणि अखिलपरिजनपरिच्छदान्वितं स्वात्मानं स्वयमेव प्रीतं कारयितुमुपक्रमते ॐ भगवान् पवित्रं वासुदेवः पवित्रं तत्पादौ पवित्रं तत्पादोदकं पवित्रं पवित्रमन्त्रमनुसन्धाय तत्सत्पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणोऽस्तु तन्नो विष्णुः प्रचोदयात् नमः मङ्गलदेव्यै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुवक्षस्थलस्थितायै नमः ॐ विष्णुपत्न्यै नमः ॐ विष्णुपत्न्यै नमः ॐ प्रसन्नाक्ष्यै नमः नाक्षे नमः ॐ नारायणसमाश्रितायै नमः नारायणसमाश्रितायै नमः ॐ दारिद्र्यध्वंसिन्यै नमः दारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः देव्यै नमः ॐ सर्वोपद्रववारिण्यै नमः सर्वोपद्रववारिण्यै नमः ॐ नवदुर्गायै नमः ॐ नवदुर्गायै नमः ॐ महाकाल्यै नमः ॐ महाकाल्यै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ त्रिकालज्ञानसम्पन्नायै नमः त्रिकालज्ञानसम्पन्नायै नमः
नमः ॐ भुवनेश्वर्यै नमः ॐ भुवनेश्वर्यै नमः ॐ श्रीं श्रियै नमः ॐ श्रियै श्रियै नमः ॐ श्रीपद्मावती देव्यै नमः ॐ पद्मावती देव्यै नमः नानाविधपरिमलपत्रपुष्पाणि कुङ्कुमानि समर्पयामि मङ्गलवाद्यम्